अथ दशमोऽध्यायः श्रीशुकवच अत्र सर्गो विसर्गश्च स्थानम् पोषणमूतयः मन्वन्तरेषाणुकथा निरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणम् वर्णयन्ते महात्मानः श्रुतेनार्थेन ना चाञ्जसा भूतमात्रेन्द्रियधितां भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैशं यात् विसर्गपौरुषस्मृतः स्थितेर्वैकुण्ठविजयः पोषणं तदनुग्रह मन्वन्तराणि सद्धर्म ऊतयः कर्म अवताराणुचरितं अवताराणोचरितम् कथा प्रोक्ता नानाख्यानोपभृंहिताः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाद्यवसीयते स आश्रय परं ब्रह्म परमात् परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रोभयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतराभावे यदा नो त्रितयं तत्रयो वेद स आत्मा स्वाश्रयाश्रयः पुरोषोऽण्ढं विनिर्भिद्य यदा स विनिर्गतः आत्मनो यनमन्विच्छन्नपोऽस्त्राक्षी चुचि शुचीः स्त्ववात्सेत् स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यथापुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुगृहतः सन्ते न सन्ते यदुपेक्षया एको नानात् त्वमन्विच्छन् योगत्तल्पात्समुत्थितः वीर्यम् हिरन्मयम् देव मायया व्यसृज त्रिधा अधिदैवमथाद्यात्मा अधिभूतमिति प्रभुः पौरुषं वीर्यं वीर्यम् त्रिधाभिद्यतच्छृणो शरीर आकाशात् पुरुषस्य विचेष्टतः ओजः बलं जज्ञे तत्त प्राणो महानसुः अनुप्राणन्तियं प्राणः प्राणन्तं सर्वजन्तुषु नरदेव नरदेवमिवानुगाः जायते प्रभोः पिपासतो चक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालो निर्भिन्नम् जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योधिगम्यते मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वैत्तस्य सुचिरं निरोधः समजायत नासिके निरभिद्येतां दोधूयती नभस्वती तत्र वायुर्गन्धवः घ्राणो न से जिघृक्षतः यदात्मनि आत्मानं च दिदृक्षतः निर्भिन्ने यक्षिणी यक्षिणीतस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभेर आत्मनस्तज्जे ृक्षतः कर्णौ कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रह वस्तुनो मृदु काटिन्यलघु गुरुवोष्णशीततां जगृक्षतस्त्वं निर्भिन्ना तस्यां रोम महीरुहाः तत्र चान्तर्बहिर्वातस्त्वचा लब्धगुणोवृतः हस्तो रुरोहतुस्तस्य नाणाकर्मचिकीर्षया तयोस्तु भलमिन्द्रश्च आदानमुभयाश्रयं गतिम् जिगेशतपादोरुरोहातेभिकामिकाम् पद्भ्यां यज्ञस्वयं हव्यं कर्मभिक्रियते नृभिः निरभेद्यम्यशिष्णो वै प्रजानन्दामृतार्तिनः उपस्त कामाणां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभिद्यत वैगुदं ततपायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिसृसो आशिसृप्सो पुरःपुर्यानाभिद्वारमपानतः तत्रापाणस्ततो मृत्युः पृथक् मुभयाश्रयम् आदि आदित्सोरहन्नपानानामासन् कुक्ष्यन्त्रणाड्यः नद्यः समुद्राश्च तयोस्तुष्टिः पुष्टिस्तदाश्रये नद्यः समुद्राश्च तयोस्तुष्टिष्ट मायां निधिद्यासोरात्मायाम् मायां हृदयं निरभिद्यत ततो मनस्तश्चन्द्रः त्वक् त्वक् चर्म मां स हृदिरं ये दोमज्जास्ते धातवः भूम्य सप्त मया सप्त माम्बुवायुभिः गुणात्मकाणीन्द्रियाणि भूतादिप्रभवा गुणाः मनःसर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसपरम् अमूनि भगवद्रूपे मया ते अणुवर्णिते उभे अपि न गृह्णन्ति मायासृष्टे विपश्चितः भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते कर्मकपरह कर्मा कर्मकपरः प्रजापतीन्मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सर सोनागान् सर्पान् किं पुरुषोरगान् प्रेतभूत रक्षपिशाचांश प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् गृहाणपि कगान्मृगान् वृक्षान् गिरीन् नृपसरीसृपान् सरीसृपान् ये जलस्त ल नभोकसः कुशलाकुशला मिश्राः कर्मणाम् गतयस्विमाः स त्वम् रजस्तमयिते तिस्रस्वरनृणारकाः तत्राप्येकैकशो राजन् भिद्यन्ते गतयस्त्रिदा यदैकैकतरोण्याभ्यां स्वभावमुपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततःकालाग्निरुद्रात्मा यः स्रष्टमिदमात्मनः सन्नियच्छति कालेन ज्ञानीकमीवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नित्तं भावेन हि परं द्रष्टुमर्हन्ति सोरयः नास्य कर्मणि जन्मादो परस्याणुविधीयते कर्तृ त्वप्रतिषेधार्थं आययारोपितं हि तत् अयं तु ब्रह्मणकल्पः स विकल्प उदाहृतः वेदिस्साधारणो यत्र सर्गाप्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहम्

यजान च चार तीर्थानी भवस्यत्वा वन्दो सुदुस्य जान कुत्रकोशार विस्तस्य संबादोत् यात्म संश्रितः यद्वास भगवाम तस्मै पृष्ठतत्व सौम्यविदुरस्य विचेष्टितम् बन्धुत्यागनिमित्तम् च तथैवागतवान् पुनः सुत उवाच राज्ञा परीक्षितापृष्ट यदवोचन्महामुनिः तद्वोभिस्ये शृणुत राज्ञ नुसारतः इति महापुराणे वैयासिक्यामष्टादशसहस्र्यां परमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः इति द्वितीयस्कन्धः समाप्तः हरि ओं तत्सत्